प्रातः स्मरामि वरुणालयं तं श्रीदत्तमार्तवरदं वरदण्डहस्तं सन्तं निजार्तिशमनं दमनं विनीता स्वान्तर्गताखिलमलं विमलं प्रशान्तं प्रातर्भजामि भुजदिष्टवरप्रदन्तं दत्तं प्रसादसदनं वरहीरदन्तं कान्तं मुदात्रेतनयं भवमोक्षहेतुं सेतुं वृषस्य परमं जगदाधिहेतुं प्रातर्नमामि प्रेतो अनसूयाः पुत्रं स्वमित्रं यमितो नसूयाः भूयां स आप्तास्त मिहार्तबन्धुं कारुण्यसिन्धुं प्रणमामि भक्त्या लोकत्रयगुरोर्यस्तु श्लोकत्रयमिदं पठेत् श्रीदत्तात्रेयदेवस्य तस्य संसारभीः कुतः इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीवासुदेवानन्द सरस्वती विरचितं श्रीदत्तात्रेयप्रातः स्मरणस्तोत्रं सम्पूर्णम्।